इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना वैश्विकदक्षिणस्य सशक्तीकरणाय एआई इत्यस्य लोकतन्त्रीकरणाय च आह्वानं कृतम्। सः नवदिल्ल्याम् अनेकेषां वैश्विकनेतॄणाम् उपस्थितौ भारत एआई इम्पैक्ट शिखरसम्मेलनम् उद्घाटितवान्। प्रधानमन्त्री नैतिकसमावेशी एआई इत्यस्य कृते मानव इति दूरदृष्टिमुद्घाटितवान्। उक्तं च यत् एआई केवलं तदा एव विश्वाय लाभं प्रदास्यति यदा तस्य आदानप्रदानं भविष्यति। फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रों वर्यः भारतस्य डिजिटल आधारित संरचनायाः प्रशंसाम् अकरोत् यत् संसारे अतुल्यमिति। मुंगेरनगरे अन्तिम सशस्त्रधारिणः माओवादिनः आत्मसमर्पणानन्तरं बिहारराज्यं नक्सलमुक्तमभवत्। सर्वोच्चन्यायालयेन उक्तं यत् निःशुल्कदानव्यवस्था आर्थिकविकासे बाधां जनयति। राज्यानि वृत्त्यावसराणां मार्गान् उद्घाटयितुम् इत्युक्तम्। अपि च आईसीसी पुरुषाणां 20x20 क्रिकेट विश्वचषक स्पर्धायां भारतेन सह शीर्ष 8 दलानां निर्णयः अभवत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना एआई इत्यस्य लोकतन्त्रीकरणस्योपरि बलं प्रदत्तम् यत् एतत् विशेषतः वैश्विकदक्षिणस्य कृते समावेशस्य सशक्तीकरणस्य च साधनं भवितव्यमिति। नवदिल्ल्याः भारतमण्डपे अनेकेषां वैश्विकनेतॄणाम् उपस्थितौ 26-2000 इंडिया एआई इम्पैक्ट शिखरसम्मेलनस्य उद्घाटनं कुर्वन् श्रीमोदी अवदत् यत् जगतः एकस्मिन् युगे प्रविशति यत्र मानवाः बुद्धिशालिनः व्यवस्थाः च सह निर्माणं सहकार्यं सह विकासं च कुर्वन्ति। सः अवदत् यत् एआई इत्यनेन कार्यम् इतोपि स्पष्टं, अधिकं दक्षं, अधिकं प्रभावपूर्णं च भविष्यति। एआई के लिए इंसान सिर्फ डेटा पॉइंट न बन जाए, इंसान सिर्फ रॉ मटेरियल तक सीमित न रह जाए, इसलिए एआई को डेमोक्रेटाइज करना होगा। इसे इंक्लूजन और एम्पावरमेंट का माध्यम बनाना होगा और विशेष रूप से ग्लोबल साउथ में। श्री मोदी अवदत् यत् भारतं न केवलं नूतन तन्त्रज्ञानस्य विकासं करोति अपितु तत् द्रुतगत्या स्वीकरोति। सः अवदत् यत् भारतं विश्वस्य बृहत्तमस्य टेक्निक पूल इत्यस्य केन्द्रमस्ति। सः अवदत् यत् नवदिल्ल्याम् एआई शिखरसम्मेलनस्य आयोजनं भारतस्य वैश्विकदक्षिणस्य च कृते गौरवस्य विषयः अस्तीति। प्रधानमन्त्रिणा उक्तं यत् मानव इतिहासे कतिपय परिवर्तनबिन्दवः सन्ति ये सम्पूर्णशताब्दम् आकारं प्रदत्तवन्तः। श्री मोदी अवदत् यत् मानव इति एआई नैतिकं तथा नैतिकप्रणालीम् उत्तरदायि शासनं राष्ट्रिय संप्रभुता सुलभं तथा सर्वसमावेशी वैधं च दृष्टिकोणम् अस्ति। सः अवदत् यत् भारतस्य मानव इति 21 शताब्द्याः एआई चालिते विश्वे मानवकल्याणाय दूरदृष्टिः महत्वपूर्णः संपर्कः भविष्यति। मैं मानव विजन प्रस्तुत करता हूं। एम मोरल सिस्टम्स एआई एथिकल गाइडेंस पर आधारित हो। ए अकाउंटेबल गवर्नेंस, ट्रांसपेरेंट रूल्स एंड नेशनल सॉवरेनिटी, जिसका डेटा उसका अधिकार। ए एक्सेसिबल एंड इंक्लूसिव, एआई मोनोपोली नहीं मल्टीप्लायर बने। वी वैलिड एआई लॉफुल हो। प्रधानमन्त्री मोदी अवदत् यत् भारतं सेमीकण्डक्टर्स् तथा चिप निर्माणेन सहैव क्वांटम कम्प्यूटिंग पर्यन्तं स्थितिस्थापक व्यवस्थायाः निर्माणं कुर्वन् अस्ति। सुरक्षित दत्तांश केन्द्राणि, सुदृढ आईटी इत्यस्य मेरुदण्डः, गतिशील स्टार्टअप्स पर्यावरणं च भारतं सुलभस्य मापनीयस्य सुरक्षितस्य च एआई इत्यस्य समाधानस्य प्राकृतिकं केन्द्रं करोति इति सः दृढीकृतवान्। कार्यक्रमं सम्बोधयन् फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रों वर्यः अवदत् यत् भारतेन यत्किमपि निर्मितं तद् विश्वस्य अन्येन देशेन न निर्मितम्।
संयुक्तराष्ट्रसङ्घस्य महासचिवः एंटोनियो गुटेरेसः अवदत् यत् एआई प्रत्येकस्य जनस्य कृते अस्ति इति। सः अवदत् यत् एआई इत्यस्य भविष्यं कतिपयैः देशैः निर्धारयितुं न शक्यते। शिखरसम्मेलने उपस्थितानां विश्वनेतॄणां स्वागतं कुर्वन् केन्द्रीय इलेक्ट्रॉनिक्स तथा सूचना प्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् सर्वकारः एआई स्टैक इत्यस्य 5 स्तरेषु कार्यं कुर्वन् अस्ति। पश्चात् प्रधानमन्त्रिणा शिखरसम्मेलने नेतॄणां पूर्णसम्मेलनं सम्बोधितं। सः अवदत् यत् एआई तन्त्रज्ञानं सर्वेभ्यः सुलभं भवेत् तथा च प्रत्येकराष्ट्रस्य लक्ष्यं भवेदिति। सः अवदत् यत् एआई इत्यस्य कृते स्पष्टमानवमूल्यानां मार्गदर्शनस्य च आवश्यकता वर्तते। तेनोक्तं यत् कृत्रिमबुद्धिमत्ता इत्यस्य वैश्विकयात्रायाम् एस्पिरेशनल भारतस्य महती भूमिका अस्ति। श्रीमोदी अवदत् यत् इतिहासं पश्यामश्चेत् मनुष्येन प्रत्येकं विघ्नं नूतनावसररूपेण परिवर्तितम्। कृत्रिमबुद्धिमत्तायाः नैतिक उपयोगस्य विषये प्रधानमन्त्रिणा 3 महत्वपूर्णानि उपायानि प्रदत्तानि। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। बिहारराज्यं नक्सलप्रभावेभ्यः मुक्तम् इति घोषितम्। मुंगेरनगरे अन्तिमस्य सशस्त्र माओवादिनः सुरेश कोडा इत्यस्य आत्मसमर्पणानन्तरं राज्यम् एतत् महत्वपूर्णं लक्ष्यम् अवाप्नोत्। मुंगेरक्षेत्रस्य डीआईजी इति आरक्षक उपमहानिरीक्षकः राकेश कुमारः अवदत् यत् पूर्वं नक्सलवादेन प्रभावितेषु 23 मण्डलेषु कस्मिन्नपि सशस्त्रः नक्सलदलं सम्प्रति सक्रियः नास्ति इति। मुंगेरस्य मण्डलदण्डाधिकारी निखिलधनराज निप्पनिकरः अवदत् यत् केन्द्रसर्वकारस्य आत्मसमर्पण पुनरवसन नीत्यानुसारं सुरेश कोडा इत्यस्मै शीघ्रमेव विहितानि लाभानि प्रदीयन्ते। अत्रान्तरे सुरेश कोडा इत्यस्य पत्नी प्रमिला देवी तस्य आत्मसमर्पणस्य निर्णयस्य विषये प्रसन्नतां प्रकटयन्ती उक्तवती यत् इदानीं कुटुम्बे शान्तिः आनन्दश्च अनुभूयते। 12-2000 वर्षे बिहारस्य 23 मण्डलानि नक्सल क्रियाकलापैः प्रभावितानि आसन्। 70-ऊनविंशतितमे दशके राज्ये नक्सलप्रभावः महत्वपूर्णरूपेण वर्धितः आसीत्, येन मध्यबिहारस्य मण्डलानि सर्वाधिकानि प्रभावितानि आसन्। केन्द्रराज्यसर्वकारयोः निरन्तरप्रयासेभ्यः 25-2000 वर्षे एकमपि नक्सलघटनायाः सूचना न प्राप्ता। तस्मिन्नेव वर्षे 20-200 नक्सलवादिनः गृहीताः, येन राज्ये शान्तेः विकासस्य च प्रमुखं साफल्यम् अनुभूतम्। सर्वोच्चन्यायालयेन उक्तं यत् निःशुल्कदानसंस्कृतिः देशस्य आर्थिकविकासाय बाधां जनयति इति। मुख्यन्यायाधीशः सूर्यकान्तः, न्यायमूर्तिः जॉयमाल्या बागची, विपुल एम पंचोली च इत्येतेषां पीठेन उक्तं यत् देशस्य अधिकांशेषु राज्येषु राजस्व न्यूनता वर्तते, तथापि ते विकासस्य अवहेलनं कुर्वन्तः एतादृशानि निःशुल्क उपहाराणि वितरन्ति। सर्वोच्चन्यायालयः तमिलनाडु विद्युत् वितरण निगम लिमिटेड इत्यस्य याचिकायां प्रवदनासीत्, यस्मिन् उपभोक्तॄणां वित्तीय स्थितेः अध्ययनं विनैव सर्वेभ्यः निःशुल्क विद्युत् वितरणस्य प्रस्तावः आसीत्। न्यायपीठेन उक्तं यत् सर्वेभ्यः निःशुल्कं भोजनं, द्विचक्रिका विद्युतं च न दत्त्वा राज्यानि वृत्त्यावसराणां मार्गान् उद्घाटयितुं कार्यं कुर्युः। आईसीसी पुरुषाणां 20x20 क्रिकेट विश्वचषक स्पर्धायां भारतेन सह शीर्ष 8 दलानां निर्णयः अभवत्। अन्ते मुख्यवार्ताः पुनः एकवारम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना वैश्विकदक्षिणस्य सशक्तीकरणाय एआई इत्यस्य लोकतन्त्रीकरणाय च आह्वानं कृतम्। प्रधानमन्त्री नैतिकसमावेशी एआई इत्यस्य कृते मानवदूरदृष्टिम् उद्घाटितवान्। फ्रांसदेशस्य राष्ट्रपतिः इमानुएल मैक्रोवर्यः भारतस्य डिजिटल आधारित संरचनायाः प्रशंसाम् अकरोत् यत् संसारे अतुल्यमिति। मुंगेरनगरे अन्तिमसशस्त्रधारिणः माओवादिनः आत्मसमर्पणानन्तरं बिहारराज्यं नक्सलमुक्तम् अभवत् इति वार्ताः।